तदुपयोगः भवति। स्था इत्यस्मिन् भवति किं सन् प्रत्ययः लगति रामचन्द्रमहाभाग क्यों शिवमुनि से स्थापिशित स्थापयितुम् इच्छासि स्थापयिषा भवितुम् अर्हति आचार्य। स्थापयिषितम् एवं आपयिषितम् तो तद् घट कुटी प्रभात न्यायेन तावदेव पर्यवसितम्। तो द्वितीये ब्रह्म न भवति इति पदम् इति पक्षः दूरात् निरस्तम्। ब्रह्म व्यतिरिक्तं किमपि अन्यत् भवति इति द्वितीय शंका अन्यपरत्व शंका अनवकाशात् औपसंहारिकैरपि बहुभिः श्रुतिलिङ्गैरभ्यस्त अभ्यस्तस्य अपि एकस्य आकाश शब्दवत् दहरत्वलिङ्गस्य च बाध्यत्वाद् उत्तरेभ्यः श्रुतिलिङ्गेभ्यो दहराकाशः परमेश्वर एव इति युक्तम् इत्यभिप्रायः। ननु भूताकाशे ब्रह्मात्मश्रुति अपहत पापत्वादिलिङ्गानाम् असम्भवेऽपि मुक्तजीवेऽपि तेषां सम्भवो अस्ति। भूताकाशे यत् आकाशः भवति भूताकाशे ब्रह्मात्मश्रुति अपहत पाप्मादिलिङ्गानाम् असम्भवः। यदि भूताकाशः पंचमः महाभूते पंचमे महाभूते अपहत पाप्मत्वादिलिङ्गानां तत्र अवकाशः नास्ति। येषां लिङ्गानाम् असम्भवेऽपि तेषां लिङ्गानां विदहराकाशे तेषां लिङ्गानाम् असम्भवेऽपि मुक्तजीवे तेषां सम्भवोऽस्ति। अपहत पाप्मा अपहत पाप्मा विजरः विशोकः अपहत पाप्मत्वादिलिङ्गानां मुक्तजीवे एतेषां सम्भवः भवति। तो यहाँ भी यदि वेदांत दिशा तत्र अद्वैती रीत्या अवच्छेदवाद प्रक्रियया एवं ऊह्यते तर्हि तु जीवावच्छिन्न आकाशे आकाशाभ्यन्तरे तत्र भवति चिदाकाशः परमाकाशः तस्मिन् भवति परमेश्वरत्वम्। तो मुक्तजीवेऽपि अनाहत अपहत पाप्मत्वादिलिङ्गानां यद्यपि भूताकाशे नास्ति सम्भवः तथापि मुक्तजीवे अपहत पाप्मत्वादिलिङ्गानां सम्भवः भवति। नैनं कृता कृते तपतः य पाप्मा उदयति पाप्मना उदयति एवं बहुभिः श्रुतिभिः मुक्तस्य पाप्मना असंश्लेष अग्रे विवक्षति किम् अश्लेष विनाशौ तदधिगमे अश्लेष विनाशौ पूर्वापरयोरघयोः। तो तदधिगमे तस्य मुक्तजीवः एवं मुक्तजीवः ज्ञानीजीवः इति क्वचित् मुक्तजीव एव ज्ञानीजीवः। मुक्तौ धर्मज्ञानविकासेन अत्र हेतुः तत्र धर्मादि अपहत पाप्मत्वादिलिङ्गानां हेतुः ज्ञानविकासः इति उक्तम्। ब्रह्मात्मशब्दवृत् प्रवृत्तिनिमित्तस्य व्यापकत्वस्य अपहत पाप्मत्वाद्याविर्भावस्य च सत्वात् सत्वादित्याशंकायामाह कथं संसारिणीति। तो संसारिणी जीवे अपहत पाप्मत्वादि व्यापकत्वादि सर्वाधारत्वादीनां कथमपि अवकाशः न सिद्ध्यति। अतएव किं प्रोक्तं ननु भूताकाशे ब्रह्मात्मश्रुत्यपहत पाप्मत्वादिलिङ्गानां सम्भवेऽपि मुक्तिजीवे तेषां सम्भवोऽस्ति। मुक्तौ धर्मज्ञानविकासेन ब्रह्मात्मशब्दप्रवृत्तिनिमित्तस्य व्यापकत्वस्य अपहत पाप्मत्वादियाविर्भावस्य च सत्वात् सो अपि पासः सत्यकामः सत्यसंकल्पः इति वाक्यशेष सिद्धेभ्यः य एते कथं संसारिणी दीपे संभवन्ति तस्मादीश्वर एव दहराकाशो अपहत पाप्मत्वादि गुणका तत्र ईश्वर इति युक्ते परमेश्वर एव ऊहनीयम्। यतो हि श्रीकण्ठाचार्य भाष्य मते आकप्ये परमाकाशे स्वशक्ति सबलितः परमेश्वर एव भवति इति उपरि विचारितम् अस्माभिः। गतिशब्दाभ्यां तथा हि दृष्टं लिंगम
गतिशब्दाभ्यां तथा हि दृष्टं लिंगं च तदयथा हिरण्यनिधि निहितं गतिशब्दाभ्याम् अति गतिः उपनिषत्सु अहरहर गच्छन्त्य एतं ब्रह्मलोकं न विन्दन्ति अनृतेन इव हि प्रत्युडाः अस्मिन् वेद अस्मिन् वाक्ये गतिशब्दम् गतिशब्दं प्रयुज्यते तो हिरण्यनिधि दृष्टान्तेन अहरह ब्रह्मलोकं गच्छन्नपि न विन्दन्ति अनृतेन इव हि प्रत्युढा इति वाक्यशेषे प्रजानामहरः अस्मिन् दहराकाशे या गतिः श्रूयते यश्च अत्र ब्रह्मलोकशब्दः ताभ्यामपि दहराकाशः परमेश्वर इव न तु कश्चित् लोकेतरः ब्रह्मलोक इत्यनेन ब्रह्मज्ञानमेव आचार्यैः अर्थः कृतम् इहापि तद्वदेव अर्थान्तरः अत्र बहुभेदः नास्ति किन्तु ब्रह्मलोको हि नाम ब्रह्मज्ञानमेव अनृतेनैव इति वाक्यशेषे प्रजानामहरः अस्मिन् दहराकाशे या गतिः श्रूयते गतिशब्दाभ्यां या गतिः श्रूयते यश्चात्र ब्रह्मलोकशब्दः ताभ्यामपि दहराकाशः परमेश्वरः तथा हि श्रुत्यन्तरे परमेश्वर एव एवं रूपं गमनं दृष्टः एवं रूपं गमनम् अहरः गच्छति अहरः गच्छन्ति अत्र एवं विधः दहराकाशे एव गमनं दृष्टम् तो दहराकाश परमेश्वरः गमनं दृष्टम् एवमेव खलु सौम्य इमाः सर्वाः प्रजाः सति सम्पत्य न विदुः सति सम्पत्स्यामहे इति तो एवमेव सौम्य सर्वा प्रजाः प्रजानां यत्किमपि सृष्टिजातं सृष्ट्यन्तरभूतं यत्किमपि वर्तते तत्सर्वं ते प्रजाः सति सम्पत्य सता सौम्य संपन्नो भवति इति छान्दोग्ये षष्ठे प्रपाठके यस्य शृंगेन मूलेन शृंग स्वप्नान्तं मे सौम्य विजानीहि अत्र स्वप्नान्तं प्रायशः तत्र सुषुप्ति एव तावत् अभिधीयते किन्तु अत्र सुषुप्ति कारणावस्थाया सता सौम्य संपन्नो भवति सर्वो जना अहरः ब्रह्मणि ब्रह्मणा संपत्यते किन्तु न जानाति यत् वयं सर्वा प्रजा सति संपद्य न विदुः सति संपत्स्यामहे इति तस्य कारणं श्रुतिरेव वदति अनृतेन इव हि प्रत्युढाः तो यदानीं गुरुणा उपदिष्टः प्रबोधितः स्वात्मानं कारणावस्थातः परतरं स्वात्मानं प्रत्यभिजानाति तदानीं तस्य स तु व्युत्थानदशायामपि और यदानीं सम्पन्नः तदानीमपि तदानीं वृत्त्यन् अनवच्छिन्न तत्र वृत्त्यनवच्छिन्न चैतन्यात्मकत्वेन वृत्त्यवच्छिन्न चैतन्यात्मकेन आत्मकत्वेन उभयथापि आत्मनः सदा सम्पत्स्यामहे सदा सम्पन्नोऽस्मि इति जानाति तावत्तु न जानाति यतो हि अनृतेन प्रत्यूढः अनृतेन आवृतः ब्रह्मलोकशब्दश्च तस्मिन् दृष्टः एष ब्रह्मलोकः सम्राट् इति होवाच किंच मा भूत् गतिशब्दयोः अन्यत्र दर्शनं ये गतिशब्दम् अहरः गच्छन्ति इति यत्रोक्तं तत्र गच्छन्ति इति पदस्य अन्यत्र दर्शनमपि शक्यते मा भूत् अन्यत्र दर्शनम् अस्मिन् प्रकरणे एकवारम् एव उक्ते सति तत्र सम्यक् दर्शनं तु गतिशब्देन हरः ब्रह्म गच्छति इत्येव अर्थः कथं सिद्ध्यति तत्र उक्तम् अस्मिन् प्रकरणे सर्वासां प्रजानां हरः श्रूयमाणं गमनं ब्रह्मलोकशब्दश्च परमेश्वरस्य दहराकाशत्वे पर्याप्तं गमकम् यतो हि अहरः स्वर्गच्छति अहरः ब्रह्मलोकं गच्छति तेन एव सर्वेषाम् एव दहराकाशस्य परमेश्वरत्वं सिद्ध्यति कथं संसारिणीति दहराकाश शब्दस्य जीवपरत्वे संसारी जीवपरत्वम् अंगीकरणीयम् अथ यदि पश्चात्र हिरण्यदृष्टान्तः वर्तते कस्यचित् गृहे प्राङ्गणे बहुधनं निखनितं वर्तते किन्तु तेन न ज्ञातं तस्य पूर्वैः पूर्वजैः तत्र बहुधनं हिरण्यादिकं निखनितम्
किन्तु तेन तैः केनापि न प्रोक्तं यत् अस्य अधस्तात् हिरण्यनिधिः वर्तते। तो यथा हि तस्य उपरि उपरि सञ्चरन्तो विन्देयुः एवमेव सर्वा प्रजा अहरः गच्छन्ति। अजानानो अनतेन प्रत्युढा अज्ञानेन आवृताः ते न जानन्ति यथा हिरण्यनिधि दृष्टान्ते हिरण्यं मम अधस्तात् यत्र मया यथा भ्रमणं क्रियते तस्य अधस्तात् हिरण्यं वर्तते इति ते हि न ज्ञायते। एवमेव सर्वा प्रजाः अनतेन हि प्रत्यूढा अर्थात अहरः स्वर्गच्छन् ब्रह्मलोकं विन्दानः गच्छन्नपि वयं ब्रह्मलोकं प्राप्ताः इति न जानन्ति। तो कथं संसारिणी इति तो संसारिणस्तु एवं विधाः किं भवति अपतपाप्मत्वादिकं सर्वाधारत्वं विभुवाद्यायतनं विभुवाद्याधारत्वं तो कथमपि न सिद्ध्यति। अतएव परमेश्वर एव दहराकाशः इति एतावता रार्थान्तितम्। अरश्च हि अच्छा ननु ब्रह्मलोकं न विन्दति इत्यत्र ब्रह्मलोक शब्दस्य परमाकाशरूप शिव पदपरत्वं युक्तम्। इत्यत्र ब्रह्मलोक शब्दस्य परमाकाशरूप शिव पदपरत्वं युक्तम्। अरश्च वैण्यश्चार्णवौ महालोके तृतीयस्यामितो दिवि इति अत्रैव प्रकरणे तत्र तस्य प्रयोगदर्शनात्। अरश्च वैण्यश्च अर्णवौ ब्रह्मलोके अर्णवः किं भवति अरः अर्णवः इत्यस्मिन् पदद्वयम् अत्र नैरुक्तिकी व्युत्पत्तिर्वर्तते अर्णव इति शब्दस्य। अरश्च वा अरश्च वैन्यश्च अर्णवौ ण्यश्च अरः अग्रे ण्यः इति कृते सति अरण्यम् अरण्यः भवति। तो अर्णवः भवति ब्रह्मलोके तृतीयस्याम् इतो दिवि इति अत्रैव प्रकरणे तत्र तत्र प्रयोगदर्शनात् तत्र तृप्ते षष्ठी समासे बुद्धिस्थे निपाद निषादस्थपति न्यायात् वास्तुयागे निषादराजस्य वर्णनं तत्र किं भवति निषादराजः स्थापत्ययागे अधिकृतः। तत्र स्थापत्य यद्यपि निषादराज अन्यत्र यज्ञेन वक्तृप्तः शूद्रः नित्यं यज्ञे अनवक्तृप्तः किन्तु निषादराजपक्षे तत्र भवति वैशिष्ट्यं निषादस्थपति न्यायान् अनवतारात् न्याय अनवतारात्। अत्र अरश्चः वैन्यश्चर्णवो ब्रह्मलोके तृतीयस्यामितो दिवि इति अत्र प्रकरणे प्रयोगदर्शनात् तत्र कृप्ते षष्ठी समासे तत्र कृप्ते षष्ठी समासे बुद्धिस्थे इति बुद्धौ षष्ठी समासः अत्र मन्ये अरश्चण्यश्च इति अरश्च है अर्णवः अर्णव इति पदे अरश्च अवैण्यश्च अर्णवौ ब्रह्मलोके तत्र अस्मिन् प्रत्ययलोपे प्रत्ययलक्षणम् अत्र षष्ठी यद्यपि अत्र सुप्लोपे सति समस्त पदे सुप्लोपः वर्तते तथापि अत्र षष्ठी समासः बुद्धौ षष्ठी समासः आसीत् इति स्थाप्य निषादपदी निषादस्थपति न्यायात् अनवतारात् अत्र निषादस्थपति न्यायः न लगति। निषादस्थपति न्यायः किञ्चित् स्पष्टं न भवति। रामचंद्र महोदय आचार्य वाक्यं मिलति निषादस्थपतिं याजयेत् इति वाक्यं श्रुतौ मिलति। तत्र यागविशेषे यथा भवद्भिरेव उक्तं कस्मिन् यागविशेषे तस्यापि यजमानत्वं परिकल्पितम् अस्ति किन्तु तत्र न्यायेन अत्र तादृश अर्थः ग्रहीतुं न शक्यते। एवं बुद्धिस्थः षष्ठी समासे सति अपि तत्र एवं अरश्चण्यश्चार्णवो ब्रह्मलोके इति अत्र तृतीयस्यामितो दिवि तृतीयस्यामितो दिवि अत्र तृतीयस्य तृतीया विभक्ति वर्तते।
विभक्तिव्यत्यये यदि षष्ठी समासः स्यात् चेत् तर्हि अपि अत्र निषादस्थपरिन्यायः न लगति। अर्थात निषादस्थपरिन्यायेन अपि अत्र षष्ठी समासः न सिद्ध्यति। एवमेव एवम् आचार्य निषादस्य स्थपतिम् इति यद् अत्र विग्रहं कृत्वा निषादं परित्यज्य अन्यस्यापि कस्यापि स्थपतेन यदि ग्रहणं क्रियते तदपि कर्तुं न शक्यते इत्येव अर्थः। जी। न शक्या इति गतिः तावत् भूताकाशेऽपि सम्भवति ब्रह्मलोकशब्देऽपि शब्दोऽपि तत्प्रकरणगत ब्रह्मलोकशब्दान्तरे कृप्तेन षष्ठीसमासेनैव समासेन परमाकाश इव हार्दे भूताकाशे अपि उपपद्यत इति आशंका निराकरणार्थं तथा हि दृष्टम् इति सूत्रविशेषं व्याचष्टे तथा हि श्रुत्यन्तर। तो ये परमाकाशः एवमपि यस्य अर्थः ऊहितुं शक्यते। परमाकाशः भूताकाशमपि व्याप्नोति, चित्ताकाशं व्याप्नोति, चिदाकाशं व्याप्नोति। एवं तत्र किं भवति यथा तत्र आसीत् हिरण्यगर्भस्य सूर्यमण्डलान्तर्वर्ति पुरुषस्य अभेदात् परमेश्वरेण अभेदात् तस्यापि किं सृष्ट्यादि तस्यापि सृष्टित्वं सिद्ध्यति। एवं परमाकाशस्य भूताकाशव्यापकत्वात् परमाकाशस्य तो स्थूलाकाशस्य अपि परमेश्वरत्वं सिद्ध्यति। तो अस्य शङ्कायाः भाष्ये गमनं दृष्टं ब्रह्मलोकशब्दस्य तस्मिन् दृष्ट इति तद्दृष्टशब्दस्य गतिशब्दविशेषणत्वेन निवेशनं फलितार्थदर्शनं न सौत्र दृष्ट पदयोजना परम्। सौत्र दृष्ट पदयोजना परं गतिशब्दस्य निवेशनं न स्वीकृतं श्रीकण्ठाचार्येण। तथापि एकवारम् अवलोकयामः। गतिशब्दात् परमेश्वरीय धराकाश शिवं मणिर्गतः प्रतीयते। गतिशब्दाभ्यां तथा हि दृष्टं लिंगम च। तो गतिशब्दः यस्मिन् अर्थे अत्र सूत्रे प्रयुक्तं तत् अनेन न स्वीकृतं। गतिशब्दाभ्यां तत्र गतिभ्यां शब्दाभ्यां द्विवचनं वर्तते। तथा हि दृष्टं लिंगम च। तस्मात् अथ शब्दः पूर्वप्रकृतापेक्षार्थो वर्णनीयः। तत्र च प्राङ्निर्दिष्टः अनन्तरं निर्देक्ष्यमाणकस्य गुणः परस्परापेक्षा समुच्चित्य उपासनीया इति सूचितं फलम्। अन्यथा अथ इहात्मानम् अनुविद्य व्रजन्त्येतांश्च सत्यान् कामाश्च तेषां सर्वेषु लोकेषु कामचारो भवति। धैर्यविद्याफलम्। आत्मानम् अनुविद्य दहराकाशावच्छिन्नं दहराकाशे दहराकाशरूपिणम् आत्मानं ज्ञात्वा ये अस्मात् लोकात् व्रजन्ति तेषां गमागमः केवलम् औपचारिकम् एव भवति। इहैव तस्य प्रविलीयन्ते प्राणा न तस्य प्राणाः उत्क्रामन्ते इत्यादि वचनात् इह आत्मानम् अनुविद्य व्रजन्ति एतांश्च सत्यान् कामान् तेषां सर्वेषु लोकेषु कामचारो भवति इति धैर्यविद्याफलविधिवाक्ये धैर्याकाशगत वस्तुजातमध्ये विशिष्य सत्यकाम पुनर्ग्रहणस्य अस्मिन् प्रकरणे प्रागुक्तानाम् अपदपाप्मत्वादीनां वक्ष्यमाणानां सेतुत्वादीनाम् एष सेतु विधरणम् इत्यादि वचोभिः धैर्याकाशगुणानां परिसंख्यार्थत्वशङ्कया सर्वेषां मुक्तवक्ष्यमाण
गुणानाम् उपास्यत्वं न सिद्ध्येत। यदि दहराकाश गुणानां केवलं परिसंख्यार्थं परिसंख्यानं भवति, ये तत्र परिसंचक्षित उपदेश साहस्यां भगवान् भाष्यकारेण लिखितं, ये उपात पुण्य पाप क्षपण परः मुमुक्षुः यत् प्रतिबद्धः स्यात् चेत् सः स विद्वान् यः साक्षात् स्वात्मा भेदेन अभ्युपगन्तुम् असमर्थः स परिसंचक्षित परिसंख्यानं कुर्यात्। ये परिसंख्यानं भवति दहराकाशगुणानाम् अपहत पाप्मत्वं विरजत्वं विशोकत्वम् इत्यादि गुणानां परिसंख्यार्थत्वम् एव एतेषां गुणानाम् अत्र उल्लेखः वर्तते इति शङ्का मा भूत् इति कृत्वा सर्वेषाम् उक्तवक्ष्यमाण गुणानाम् उपास्यत्वं न सिद्ध्येत। यदि दहराकाश गुणां परिसंख्यानं प्रायशः पूर्वं परित्यज्य उत्तरोत्तरे तादृशी आत्मबुद्धिर्वा ब्रह्मबुद्धिर्वा क्रियते, तो यदि सर्वेषां गुणानां दहराकाश गुणेषु एव यदि परिसंख्यानबुद्धिः क्रियते, परिसंख्या ये न्यायशास्त्रे परिसंख्यानं भवति, परिसंख्यार्थत्व परिसंख्या ये किं भवति, परिसंख्या ये इदानीं न स्फुरति, परिसंख्यानं एवं तत्र यथा तात्पर्यं भगवद्भिरेव आचार्य वर्णते परितः परिसंख्यानं तर्हि उत्तरोत्तररूपेण आत्मभावना परिसंख्यानं ध्यानेन कर्तुं शक्यते इत्यपि अर्थः वक्तुं शक्यते। एकस्तु परिसंख्याविधिरस्ति पञ्चपञ्चनखाभक्ष्याः, तर्हि इतरव्यावर्तनपूर्वक अहिंसायामेव तस्य तत्र विरोधे पर्यवसानं भवति। तादृश परिसंख्याने मन्ये यत्र तात्पर्यं नास्ति, यथा आचार्येण वर्ण्यते यत् तादृशगुणानाम् आत्मत्वेन बुद्धि कृत्वा तत्र तत्र गन्तव्यं यत् साक्षात् ज्ञानं कर्तुं न शक्नोति। सर्वेषाम् उक्तवक्ष्यमाणगुणानाम् उपास्यत्वम् एव न सिद्ध्येत। यदि केवलं दहराकाशगुणानां परिसंख्यानार्थम् एव एतेषाम् उल्लेखः वर्तते इति शङ्का स्यात्। तत्र जी सत्यान् भगवन् परिसंख्याविधिः एकः पितृ मातृ भ्रातृ स्वसिरी सखी गंध माल्या अन्न पान गीत वादित्र स्त्री प्रभृतीनाम् उपासक भोग्यानां वाचकः। यतो हि यत्र दहर विद्यायाः उपासकस्य फलस्य प्रसंगः वर्तते, तो तत्र यत्किमपि येषु यत्किमपि वर्तते यच्च न वर्तते तद्दहर उपासकः संकल्पे नैव उपस्थापयितुं समर्थः जायते। पित्रादि अनुक्रमगणनानन्तरं तयिमे सत्याः कामा अनृताभिधाना इति श्रुतैव तया विवृतत्वात्। सच सत्यकाम शब्दः पितृमात्रादिरूपचेतनात्मक सकल भोग्य रूपत्वार्थाविधानात् अविधान द्वारा भावात् सदृशस्य निर्तिशय प्रेमास्पदस्य दहराकाशगतस्य निर्तिशयानन्दलक्षक इति वक्ष्यते। तत्र सादृश्यं वर्तते। पितृमात्रादिषु परम प्रेमास्पदत्वं भवति। लिखितं पंचदशीकारेण ये प्रियं तां रोत्स्यतीति अस्य ये आत्मव्यतिरिक्तेषु परमप्रेमास्पदत्वं निदधानाः सन्ति तेषां ते आपाततः दुःखिनः एव। तो येषां सादृश्यं यथा परमाकाशे परमप्रेमास्पदत्वं भवति निर्दिशयानन्दत्वात्, एवमेव येषु अपि आनन्द पितृमातृ भ्रातृ स्वसिरी सखी गंधमाल्यान्नपान गीतवादित्र स्त्री प्रभृतीनां तेषाम् उपासक भोग्यानां वाचकः। तो तत्र उपासक भोग्यानां वाचकत्वं भवति केवलं सामान्य निरतिशय प्रेमास्पद सदृशस्य भोग्य रूपत्व अर्थाभिधान द्वारा भावात्। यद्यपि पितृमात्र्यादि रूप चेतनात्मक सकल भोग्य रूपत्व अर्थाविधान द्वारा भावात् सकल भोग्य रूपत्वा अर्थ अविधान द्वारत्वं पितृमात्रादीनां न भवति, केवलं सादृश्य मात्रं भवति।
एवमेव सदृशस्य निरतिशय प्रेमास्पदस्य दकराकाशगतस्य निरतिशयानन्दस्य लक्षका इति उच्यते। हे दहराकाशे तत्र सुषुप्ति अवस्थायां यदि अतीव प्रेष्ठः अपि किं न स्यात् तं विहाय अपि यावत् स तु न अपूयते तावत् शोभितुं न शक्यते, तावत् निद्रा नैव आयाति। तो सर्वं न हि सर्वपरित्यागमन्तरेण सुखी भवेत्। सर्वथा आयासवर्ज्या सुषुप्त्यवस्था पितर्येव भवति। इदानीमेतेषां पितृमात्रादिरूपचेतनात्मकसकलभोग्यानां यावत् विसर्जनं न भवति। केवलम् अत्र सादृश्यात् एव एतेषाम् उल्लेखः वर्तते। तस्मात् धृत्यादिमहिमवर्णनं बहिराकाशविषयम् एव इति भावः। तत्र कदाचित् सादृश्यं गमयितुं अन्येषां पितृमातृस्वस्रा इत्यादीनाम् उल्लेखेन येषु अपि परमप्रेमास्पदत्वं भवति इति विभ्रमः मा भूत् इति कृत्वा केवलं सादृश्यमात्रम् अपि एते। यथा भवति मिष्टान्न स्वादुभोजनादिभ्यः तृप्तस्य यथा प्रसादः जायते, साधुभोजनादि तृप्तिश्च जायते, प्रसादस्य जायते, एवमेव त्रिधा भोगं निबोधत इति केवलं स्वस्य बुद्ध्यादौ अवताराय एव श्रुत्याः पितृमात्रादि चेतनात्मक सकल भोग्य रूपत्वं प्रतिपादितम्। न च वाच्यं विधारकत्वमात्रोपपत्तौ अपि लोकानाम संभेदाय सेतुरिति। विशेषणं भूताकाशे नोपदेश सेतुविधरणं तच्च भूताकाशे न उपपद्यते। तेन हि विशेषणेन यथा जलमग्नि जलमध्ये निबद्ध सेतुर्जलराशि मत्थ जलराशि द्वयस्य असंकराय भवति, एवं अयमपि लोकवृन्दस्य एतावत् प्रतिपाद्यते। ये प्राचीन काले सेतुः प्रायशः बन्ध, यथा इदानीं बांध इति नामधेयः निर्मीयते, तटद्वयोः जलराशिद्वयोः असाङ्कर्याय भवति। तत्र जलराशिद्वयोः असाङ्कर्ये यथा सेतु इति प्रायशः ये सेतुबन्धेपि एवमेव भवति। प्राचीनकाले सेतुः नाम बांध इत्यस्य पर्यायः भवति। इदानीं तु सेतुः पुल् इति नामधेयः भवति। एवमेवं पारगमनमपि कर्तुं शक्यते, जलबन्धनमपि तेनैव कर्तुं शक्यते। भागद्वयं जलस्य भवति, तत्र मध्ये सेतुस्तिष्ठति। जलमध्ये निबद्ध सेतुः जलराशि यद्वयस्य असंकराय भवति, एवमपि लोकवृन्दस्य इति एतावत् प्रतिपाद्यते। एष सेतु विधरणम् इत्यस्य अत्र व्याख्यानं वर्तते। इदं भूताकाशे न भवति। एष सेतुर्विधरणम् इति भूताकाशे, तत्र आकाशे तत्र भागद्वयोः कल्पना न शक्यते। यस्य निबन्धनं स्यात्, यस्य साङ्कर्यं व्यावर्तनाय सेतुः निबध्नीयात्। एवम् आचार्य भूताकाशत्वात् जडत्वात् आनन्दे तत्र आनन्दरूपस्य स्थानद्वयस्य विभागः तेन कर्तुं कथं शक्यते? अतः तदतिरिक्तः एव कश्चित् दहराकाशरूपसेतुः ग्राह्यः, यः भूतानन्दानां पार्थक्यम् उपस्थापयति, निरतिशयानन्दस्यापि उपस्थितिं कारयति मन्ये इत्येव तात्पर्यं भवितुमर्हति। भूताकाशो न स्यात् तेषां संकर स्यात् एव इति शङ्का प्रतिपाद्ये न इति शङ्का अपाकरणार्थत्वेन अपि अस्मिन् उपलब्धिः इति। तत्र इदं भूताकाश साधारणम् एव, भूताकाशेऽपि तद्भवत्येव। तत्र जलराशिद्वयस्य असंकराय भवति लौकिकं सेतुबन्धः, सेतुबन्धनादिकं सेतुनिबन्धनम्, एष सेतुर्विधरणम्। यदि भूताकाशेऽपि एवं स्यात्, भूताकाश साधारणमेव, यदि लोकानाम् अन्तरावकाशात्मकः भूताकाशो स्यात् तेषां संकर स्यादेव इति शंका प्रतिपाद्यते। अत्र किञ्चित् विचारणीयम्। लोकानाम् अन्तरावकाशात्मकः भूताकाशः यदि न स्यात्,
तो तेषां संकरः स्यात्। भूताकाश लोकानाम् अन्तरावकाशात्मकः भूताकाशः न स्यात्। अत्र अवच्छेदवाद प्रक्रियायां तु एवं वरं स्यात्, किन्तु प्राय सिद्धान्तेन स्वीक्रियते। यतो हि मठाकाशः घटाकाशान्तरवर्ती घटाकाशान्तरित धूलियादिभिः न सङ्कीर्यते। एवमेव एवम् आचार्य। न स्यात् तेषां संकरः स्यादेव इति शङ्का प्रतिपाद्यते, किन्तु स्थावरजङ्गलात्मक सकललोकव्यवस्थित तत्तत् स्वभाव आकृत्यादि असंकरापादन सर्वनियमन शक्तिमत्तरूप परमेश्वराधीन विधारकत्वरूपः कश्चन महिमा प्रतिपाद्यते। एष सेतुर्विधरणम् इति। तत्र सेतुविद यद्यपि यदि कयाचित् रीत्या पंचाकाशेषु आगमिकानां पंचविधाकाशा भवन्ति। भूताकाशः अपंचीकृत पंचमहाभूताकाशः, पंचीकृत पंचमहाभूताकाशः, सूक्ष्माकाशः, चित्ताकाशः, चिदाकाशः, परमाकाशः। यदि येषाम् आकाशद्वयोरन्तर्वर्ती कश्चित् तत्र आकाशद्वयोरन्तर्वर्ती कश्चित् साङ्कर्य व्यावर्धनाय कश्चित् सेतुः स्यात्, मनः तत्र सेतुः तु भौतं न भवितव्यं। तो सेतुः इति तत्र लाक्षणिक रीत्या सेतुविधरणम् इति वरं स्यात्, किन्तु तत्र स्थावरजङ्गमात्मक सर्वलोक व्यवस्थितत्व तत्स्वरूप स्वभावाकृत्यादि संकरा आपादन सर्वनियमन शक्तिमत्वं तत्र न भवति। तत्तु केवलं परमाकाशावच्छिन्न स्वशक्तिशबलितः परमेश्वर एव सिद्ध्यति। कश्चन महिमा प्रतिपाद्यते। महिमा अस्य एवं भूतस्य महिम्नो अस्मिन् परमेश्वरे एष सर्वेश्वर इति श्रुतौ अनुपलब्धेः। तो केवलम् अस्य भूताकाशे एष परमेश्वर एष सर्वेश्वरः एष सर्वज्ञः एषोऽन्तर्यामी एष सर्वे एषोऽन्तर्यामी एष प्रभवः प्रभाप्ययो हि भूतानाम् एष सर्वेश्वरः एषोऽन्तर्यामी एष सर्वेश्वर एषोऽन्तर्यामी एष सर्वज्ञः एषः एष सर्वज्ञः प्रभाप्ययो हि भूतानाम् इति श्रुतावनुपलब्धे। तो तत्र एष सर्वेश्वरः इत्यादि लिङ्गानां तत्र आकाशे न संभवति एतानि लिङ्गानि लोकानाम् असंभेदाय इत्यत्रापि तत्प्रतिविज्ञानात् च इति भावः। लोकानाम् असंभेदाय लोकानाम् अन्योन्य स्वदर विजातीय इत्यादि भेदादीनां व्यावर्तनाय अपि तत्र आकाशस्य एवं लिङ्गानाम् उल्लेखः वर्तते। अत्र पूर्वपक्षेण ननु यद्येष सर्वेश्वरः इत्यादि येष सर्वेश्वर विदारण्यकश्रुतिः वर्तते। माण्डुक्यश्रुतिः यद्येष सर्वेश्वर इत्यादि विधारण्यकश्रुति अनुसारेण सेतुर्विधृति इत्यस्य ऐश्वर्याधीनं विधारकत्वं प्रतिपाद्यं स्यात्, तर्हि दहराकाशः परमेश्वरो न स्यात्। तो एष सर्वेश्वरः अस्मिन् एष सर्वे विधारण्यक श्रुतिः इदानीं न स्फुरति। अत्र कोऽपि उपनिषत् न वर्तते। एष सेतुर्विधरणम् अत्र माण्डुक्यश्रुतिः नास्ति, किन्तु विधारण्यकश्रुतिः वर्तते। तर्हि दहराकाशः परमेश्वरो न स्यात्। यतो एवं न भवति, यतो हि एष सेतुर्विधृतिः अत्र ऐश्वर्याधीनम् एव विधारकत्वं प्रतिपादितम्, अतएव दहराकाशः परमेश्वर एव, किन्तु तदन्तर्वर्ती एव परमेश्वरस्य, दहराकाश अन्तर्वर्ती परमेश्वरस्य। बृहदारण्यके च यैषोऽन्तर्हृदय आकाशः तस्मिन् शेते सर्वस्य वशी सर्वस्य ईशानः सर्वस्याधिपते इति उपक्रम्य येष सर्वेश्वरः इत्यादि आमनानादि इत्याशंका निवारणार्थं सूत्रम् अग्रिमं सूत्रं वर्तते प्रसिद्धेश्च। तो छान्दोग्य उपनिषद प्रसंगम अत्र
एष सर्वेश्वरः इति पक्षः बृहदारण्यकोपनिषत् इत्यस्य अत्र प्रस्तुतं। तस्य समाधानार्थं द्वितीयं सूत्रं वर्तते। अधिकरणं तु एक एव। अधिकरणं तु एक एव। दहराधिकरणे द्वितीयं सूत्रं प्रसिद्धेश्च अतो विदहराकाशः परमेश्वरः दहरं विपाप्मं परमेश्मभूतं यत् पुण्डरीकं पुरमध्यसंस्थं तत्रापि दहरं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम्। महोपनिषदे वर्तते, कैवल्योपनिषदे अपि वर्तते। हरदपुण्डरीकं विरजं विद्यारभ्य उमासहायं परमेश्वरं विभुं त्रिलोचनं नीलकण्ठं प्रशान्तं ध्यात्वा। अत्र ध्यात्वा ये शनैः सूक्ष्मैः शनैः धियं न्यसेतीति रीत्या आदौ स्थूलं रूपं परमेश्वरस्य उमासहायम्। उमासहाय अत्र बहु देवी प्रणवरीत्या उकारं पुरतः निधाय तदनन्तरं मकारः पश्चात् अकारः सर्वान्ते नियुज्य उमा इति शक्तिप्रणवः निष्पादितं। तेन तस्य सहायम् उमासहायम्। अत्र सहायम् उमया उपेतं परमेश्वरं विभुं त्रिलोचनं मात्रमानमेय इति नेत्रत्रयविपेक्षया नीलकण्ठं प्रशान्तं। नीलकण्ठ इत्यपि तत्र भवति विकारोऽपि श्लाघ्यः भुवनभयभङ्गव्यसनिनः। तत्र नीलकण्ठः प्रशान्तं ध्यात्वा इत्यादि कैवल्योपनिषदि च परमेश्वरस्य उमासखस्य दहरपुण्डरीक मध्यवर्तित्वेन उपास्यत्वं प्रसिद्धं। ततोपि परमेश्वरो दहराकाशः। ननु दहरपुण्डरीक मध्ये दहराकाशान्तरवर्ती वर्तित्वेन उपास्यत्वं स येषो अन्तर्हृदय आकाशः तस्मिन् शेते सर्वस्य वशी सर्वस्य ईशानः इति उपनिषदन्तरे अन्ये प्रसिद्धं परमेश्वरस्य इह दहराकाशत्वेन इति विरोधः इति चेत् तथापि दहराकाशमध्यवर्ती न परमेश्वरः उपास्यः किन्तु दहराकाशे परमेश्वर धर्माणाम् अभदपाप्मत्वादीनां संबंध प्रतीते दहराकाशत्वम् अपि अस्य चिदंबर रूपतया इति न विरोधः। तेनापि अस्माकं दहराकाश यदि दहराकाश पक्षे उपनिषदन्तरे यद् परमेश्वरस्य इह दहर आकाशत्वेन यः विरोधः आयाति तेनापि अस्माकं पक्षहानिः न भवति। तत्रापि दहराकाश मध्यवर्ती न परमेश्वरः उपास्य किन्तु दहराकाश मध्यवर्ती परमेश्वरः तत्र न उपास्यः किन्तु दहराकाशे परमेश्वर धर्माणाम् अपहत पाप्मत्वादि धर्माणां संबंध प्रतीतेः। तत्र संबंध प्रतीतिः कथं भवति सादृश्या संबंध प्रतीपेः दहराकाशत्वम् अपि यस्य चिदंबररूपता तो दहराकाशत्वम् अपि चिदंबररूपत्वं चिदाकाशरूपत्वं तो तेन परमेश्वरस्य चिदाकाशरूपत्वं तु सर्वोत्कृष्टत्वं मन्यते एव। अत एव हृदयाकाशत्वम् अप्यस्य चिदंबररूपतया न विरोधः। एवं भूतस्य महिम्नो अस्मिन् परमेश्वरे सर्वेश्वर इति जात छान्दोग्यश्रुतौ तावद् अपहत पापत्वादि गुणान्वय स्वारस्यात् दहराकाशः परमेश्वरः प्रतीयते। अकरं पापम् इत्याद्यश्रुतौ अपि गगनं विशोक इत्यपहत पापत्वादि अनन्तरं तद्विशोकत्वान्वय प्रत्यभिज्ञानात् गगनशब्दोक्तो दहराकाशः परमेश्वरो विवक्षित इति प्रतीयते। कैवल्योपनिषदि तु हृदपुण्डरीकान्तरवर्तित्वेनैव परमेश्वरस्य उपासना विधीयत इति न तत्र तदन्तरवर्ती आकाशान्तर्गतत्वेन तदुपासना विधानम् इति शङ्कावकाशोऽस्ति। हृदयाकाशाभ्यन्तरे तत्र भवति किं परमेश्वरः तस्य उपासना विधीयते इति तत्र शङ्का नास्ति। तस्मात् दहरपुण्डरीकवर्ती परमेश्वर इत्यत्र श्रुति अनुरोध सत्वाद इह अपहत पाप्मत्वादि अनवय स्वारस्यानुरोधेन दहराकाशः परमेश्वर इत्यत्र नानुपपत्तिरिति भावः
पूर्वपक्षबीजम् उद्घाटयति ननु इति। ये पूर्वपक्षबीजम् अत्र मन्ये दिव्ये ब्रह्मपुरे येषे ब्रह्मव्योमन्यासः प्रतिष्ठिता तस्यान्ते सुशिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। अन्यत्र तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थिता नीलतो यदमध्यस्था विद्युल्लेखे विभासुरा तस्याः शिखायाः मध्ये परमात्मा व्यवस्थितः इति वाक्यान्तरं संगृह्यते। विरोधः को वर्तते क्वचित् दहराकाशः परमेश्वरः प्रतीयते क्वचित् अन्तर्वर्ती इति विरोधात् अनिर्णयः प्राप्तः इति भावः। क्वचित् तु दहराकाशः परमेश्वरः क्वचित् दहराकाश अंतर्वर्ती परमेश्वर तत्र वर्तते दहराकाश एव परमेश्वरः क्वचित् दहराकाशान्तर्वर्ती परमेश्वरः इति परमेश्वरस्य तत्र द्वयोः विरोधापि आयाति वाक्यान्तरे और द्वयोः तस्य विरोधात् तत्र निर्णयः अत्र न भवति कि परमेश्वरः दहराकाश एव दहराकाशान्तर्वर्ती वा इत्यस्य समाधानं विचारः श्वः भविष्यति। बॉबी वज्जी प्रणम्यन्ते पामिचरणम्। पठ्यताम् अथ इदानीं प्राणस्यापि शक्ति प्रकर्ष वर्णन मुखेन मातरं स्तौति। प्राणस्यापि शक्तौ लयः प्राणः अपि शक्तितत्त्वे प्रविलीयते। प्राण येष यमकाल उच्यते प्राण एष यमकाल उच्यते मध्यवाह तनुरग्निमं वयः मध्यवाह तनुरग्निमं वयः रुद्रमेतदुपनीय खं परम् रुद्रमे तदुपनीय खं परम् प्रसर्ग विमुखं करोष्यमुम्। तत्र सर्ग विमुखं करोष्यमुम्। अत्र अन्वयः एवं भविष्यति हे अम्ब यः प्राणः एषः प्राणः स यमकाल इति उच्यते। यमकालः कथं प्राणस्य प्राणः यमयति इति यमः यमकालः यमश्च असौ कालश्च इति यमकालः प्राण येष यमकाल उच्यते। मध्यवाह तनुरग्निरम्बयः यः प्राणः कीदृश प्राणः मध्यवाह तनुरग्निः मध्यवाह दक्षवाह सूर्यः वामवाह चंद्रः मध्यवाह अग्निः तत्र स्थितः प्राणः यमकाल इति यमश्च कालश्च सौ इति यमकालः। रुद्रम एतद् रुद्रम अग्नि रुद्रात्मकं प्राणम् उपनीय खं परं खं अत्र परमाकाशे तं प्राणं तं रुद्ररूपं मध्यवाह सुषुम्ना ब्रह्मनाडीम् अवलम्ब्य यः उन्नीयते यत्र तत्र स्वयं उन्नीय तत्र भगवत्याः हठः अत्र न भवति किमपि हठयोग साधनं तत्र न भवति उक्तं केन क्षेमराजेन क्षेमेन्द्रेण सुख सुख किं सुखोपायः तत्र भवति आसन प्राणायामादि यंत्रणात् त्रोटनम्। तो अत्र रुद्रम एव उपनीय यः अम्ब हे अम्ब त्वम् एतद् रुद्रम उपनीय उपरि नीत्वा परमाकाशे नीत्वा तत्र सर्गविमुखं करोषि। सर्गविमुखं पुनः ततः सृष्टिर्भवति भूयस्यात् प्रतिमीलनम् तत्र निरोध संस्कार व्युत्थान संस्काराणां निरोधः एव तत्र सर्ग वैमुख्यम्। स्वस्मिन् प्रविलापति प्राणमपि स्वस्मिन् प्रविलापयति तो ततः सर्वं जनयति प्राणश्चेतोंशोन पुरुषः पुनः प्राणादिद्वारेण पुनः सर्वेषां सृष्टिः भवति। तो तत्र भावी सृष्टिबीजम् अपि भर्जयति तस्य भर्जनं भवति तत् इत्येव सर्गवैमुख्यम्। सृष्टिवैमुख्यं भवति संहारः सृष्टिविमुखं तत्र सृष्टिविमुखं करोषि अमुम् अमुं प्राणं रुद्रं वा
मध्यवाह तनुर्वहति शरीर प्राणधारण पोषणादि कृत्य जातं निर्वहति इति वाह। प्राणस्य नाम वाह किं भवति? वह प्रापणे धातु। यदा विवाहः भवति, विवाहः जानाति भवि? कि विवाहः भवति वहनं, ये शिरसि भारादिवहनं भवति तस्य नाम भवति विप्रकर्षेण वहनं विवाहः। एवमेव वायुः, प्राणवायुः पोषणादिकृत्यं निर्वहति, अत एव प्राणवाह। अन्यत्र वह वाह भवति प्रवाह, प्रपूर्वकं वह इति धातोः प्रवाह, सततं प्रवहनशीलत्वात् प्राणस्य प्रवाह। हृदयादेव प्राणसञ्चारश्रवणात् पञ्चसु प्राण एव मध्ये हृदयदेशे प्रवहनशीलत्वात् मध्यवाहपदेन तत्र स्थत्वेपि सर्वशरीर शरीर संधारणक्षमत्वात् मध्यवाह एव तनुः शरीरं यस्य इति कृत्वा मध्यवाह तनुरेष शरीरस्थः प्राणं यमयति इति यमः कर्तरि। अत्र प्राणस्य शरीरस्य नियामकत्वात् प्राणः यमयति इति यमः कर्तरि। अच ये प्राणायामः प्राणान् प्राणायामः प्राणानाम् आयामः, प्राण एष यमकाल उच्यते इत्यपि अस्य अर्थः शक्यते। कर्तरि यत् सचासो काल इति नियन्त्रक कालं नाम्ना प्राधान्यात् उच्यते। एवं भूतो यो रुद्रम उग्रमग्निं कालाग्निं, रुद्रम उग्रमग्निं कालाग्निरुद्रम, कालाग्निरुद्रम परम खं चिदाकाशम उपनीय प्रापय्य असुं पूर्वोक्तं तत्राकाशे सर्वमुखं संहारोन्मुखं करोषि तम इति शेषः। तो तत्सर्वं भगवत्या एव करणीयम्। भक्तेन साधकेन योगिना केवलं भक्तिरेव देवी एव स्तूयते, अभ्यर्थ्यते, अन्यत् सर्वं देव्याः स्वयं साध्यते। यमस्वरूपस्था रूपातीत स्वरूपगा सा कला लीयते यस्यां यमकाड़ी तु सा स्मृता। यमस्वरूपस्था, पुरा यमस्वरूपस्था कथं प्राप्तं? पुरा एकस्मिन् श्लोके आगताः। तो यमम् अपि किं महाकालमलं ग्रसन्ति, यमम् अपि आत्मसात् करोति भगवती। यमम् अपि आत्मसात् भगवत्या इदानीं क्रियते, तदनन्तरं लोकानां नियमनं कथं स्यात्? उच्यते सा एव यमरूपेण स्वयं भगवती स्वात्मानं कालकर्षिणी माता स्वयं स्वात्मानं व्यवहरति। यमः नाम कालकर्षिण्या पृथक् कश्चित् वस्तुः नास्ति। कालस्तु पूर्वमेव भगवत्या कबलीकृतः। एवमेव तत्र उक्तं यमस्य कालस्य ब्रह्माण्डपुराणे कथानकं वर्तते। भण्डासुरेण त्रस्ताः सन्त्रस्ताः देवादयः स्वात्मानं बह्नौ चिदग्नौ चिक्षिपुः, सर्वे भस्मसात्। तदानीं ततः भगवत्या स्वप्रभवेणैव सर्वेपि देवता यथावत् उज्जीविता। तो ते देवता वस्तुतः देवता न सन्ति, ते वस्तुतः भगवत्या एव स्वरूपभूताः। किं वर्तते एकम् अस्य अर्थः केनचित् विदुषातीव निगूढो अर्थः तत् अर्थगृहीतं कृतम्। पुरारातेरन्तः पुरमसि ततस्तच्चरणयो सपर्या मर्यादा तरगणनानाम सुलभा तथा ये ते नीता शतमकमुखाद्यादिविशता तवद्वारोपान्तस्थितिभिरणिमाद्याभिरमत् अमराः अणिमादिस्थितिभिः तवद्वारोपान्तः स्थिताः। एवं केनचित् अर्थः कृतः। ये सर्वेभ्यः न स्वीकृतं, किन्तु एवम् अस्य अर्थः इन्द्राग्नियमनिर्देवरुणो वायुकुबेर इत्यादयः देवताः ते सर्वे वस्तुतः देवता स्वर्गान् निराकृताः, वण्डासुरेण प्रताडिता, ततः गत्वा खेदखिन्नाः सन्तः स्वात्मानं चिदग्नौ हुतवन्तः। ततः पुनः ये व्युत्पादिताः देवताः ते सर्वे भगवत्या एव रूपम्।
अपरेपि वर्तते। त्वदीयं सौन्दर्यं तु हिनगिरिकन्ये तुलयितुं कवीन्द्राकल्पं ते कथं विरञ्चे हृदयः यदा लोकौत सुख्याद् अमलललना यान्ति मनसा तपोभिर्दुष्प्रापम् अपि गिरीशसायुज्य पदवी अस्य अमरलना इति पदस्य अमरा एव ललना इति कैश्चित् अर्थः कृतः कर्मधारय अमराणां ललना इति तु इत्युक्ते साधारणो अर्थः किन्तु अमरललना ललनाभावं प्राप्ता अमराः अमरललना यान्ति मनसा तपोभिर्दुष्प्रापमपि गिरीशसायुज्यपदे इहापि तु या अमरललना ते ललना भूत्वा अमराः इन्द्राग्नियमनिरुति वरुणकुबेरादि देवताः सर्वे भगवत्या परितः पार्षदरूपेण निवसन्ति चक्रमसु स्पष्टं भवति किं नाम बॉबी भट्ट जी ये प्रश्नम् आसीत् सा कला लीयते यस्यां यमकाली तु सा स्मृता यमकाली कुतस्मात् प्राप्ता या भगवती यमरूपं विभर्ति यमरूपेण विराजमाना कालिका भगवती सा एव यमकाली क्रमस्तोत्रेऽपि लिखितं पठ्यतां सर्वार्थसङ्कर्षणसंयमस्य सर्वार्थसङ्कर्षणसंयमस्य यमस्य जन्तुर्जगतो व्यमायौ यमस्य यन्तुर्जगतो यमाय वपुर्महाग्रासविलासरागात् वपुर्महाग्रासविलासरागात् सङ्कर्षयन्तीं प्रणमामि काली सङ्कर्षयन्तीं प्रणमामि काली सर्वार्थसङ्कर्षणसंयमस्य यमस्य जन्तुर्जगतो यमाद का यः सम्पूर्णं जगतीं नियमयति तस्य यमस्य अपि यमाय तस्यापि शासनं कया क्रियते भगवत्या क्रियते यह सर्वार्थं संकर्षते सर्वार्थ अर्थात पृथिव्यादिभूतानां भूतभौतिकानां जीवानां सर्वेषां संकर्षण रूपेण येन संयमनं क्रियते तस्यापि संयमनं केन क्रियते कालिकाया कथं क्रियते वपुर्महाग्रासविलासरागा ये महाग्रासः भवति चरवणानन्तरं किं भवति अलङ्ग्रासः अलङ्ग्रासरीत्या ये भगवत्या यः शरीरं येन शरीरेण महाग्रासविलासे रागः भवति महाग्रासविलास ये तो चर्वणं के ये कवलादिकं मुखे न्यस्य तत् चर्वणं कृते तदनन्तरं निगीयते तत्तु तस्य प्रपञ्चे तस्य एकदेशात् अन्यदेशे स्थापनमात्रं भवति सम्पूर्णं विश्वं पृथिव्यादिधरण्यन्तं कालाग्निरुद्रात् शिवान्तं और पंच कलात्मकं तेषु अन्तर्वर्ती विंशत्यधिकद्विशतबहुनात्मकं यत् किमपि मेय जातं तत् सर्वम् एकस्मिन्नेव एकमुष्टम् एव ग्रसितुं यः अतीव अनुरक्तः तोकं ग्रासः न एकमुष्टम् एव सम्पूर्णं मेयजातं कवलीकुर्वती या संकर्षयन्तीं प्रणमामि काली क्रमस्तोत्रलक्षणेन चिदगगनचन्द्रिकोकुतलक्षणस्य साम्यं सुस्पष्टमेव एतेषां केषाञ्चित् श्लोकान् पुरस्कृत्य कैश्चित् एवं परिवादः प्रसारितम् यद् ये कश्चित् क्रमस्तोत्र इत्यस्य पञ्जिका आसीत् तत् केनचित् कालिदास इति अपरपर्यायेन सुनाम्ना प्रकाशितम् इत्येव भवति चिदगगनचन्द्रिका तत्सर्वेभ्यः तत्र शास्त्रपरम्परातः तु गुरुपरम्परातः अपि न स्वीक्रियते शास्त्रपरम्परातः अपि न स्वीक्रियते तद् केवलं केषाञ्चित् आग्रहविशेषः वर्तते अथ इदानीं प्रलयाग्निमरीचयो भीमपराक्रमा विमर्शाख्यकाली शक्त्या स्वात्मनि विलापिता इति शक्तिस्तुतिमुखेन मातरं लोकोत्तरमहिमां स्तौति कालाग्निरुद्रप्रलये लयमेति यस्यां
कालाग्निरुद्रभुवनः प्रथमं भवति। भवता अत्र मृगेन्द्रतन्त्रम् अधीतं किं? न अधीतं। तदानीं भवान् न आसीत्, दिवाकरमहाभागेन अधीतम्। मृगेन्द्रतन्त्रे कालाग्निरुद्रभुवनस्य निरूपणं वर्तते। इदानीं ये किं भवति, इदानीं बाली सुमात्रा तत्र ये ज्वालामुखी इत्यादिकं भवति, तत्र यातायातं स्थगितं ज्वालामुखी इत्यनेन। तत्र ज्वालामुखी एव भवति कालाग्निरुद्रः। तो पृथिव्याः पाताललोके कालाग्निरुद्रः वैष्णवानां वैखानस आगमस्य मध्ये असङ्कर्षणस्य फूतकारेण कालाग्निरुद्रः उद्दीप्यते। तेन सम्पूर्णं सृष्टिप्रपञ्चं शुष्को गोमयपिण्डवत् भस्मसात् भवति। कालाग्निरुद्रः सम्पूर्णं सृष्टिजातं भस्मसात् कृत्वा क्व याति? भगवत्यां लयमेति। अव्यक्तरूपिण्यां कालगर्षिणी दीप्यां प्रविलीयते। प्रलयाग्निमरीचयो भीमपराक्रमा। ये प्रलयाग्निमरीचयः ये साधारणा तो न भवन्ति। प्रलये दावाग्निः भवति, बडवाग्निर्भवति। किञ्चित् 2 3 4 5 मासपर्यन्तं यदि अधिकं कदनं क्रियते 1 मासपर्यन्तं पुनः प्रशाम्यन्ते। कालाग्निरुद्रः यदि उद्दीप्तः यावत् सम्पूर्णं सृष्टिप्रपञ्चं न दहति तावत् न प्रशमति। तो तादृशः भीमपराक्रमाः प्रलयाग्निमरीचयः विमर्शाख्याः कालीशक्तयः स्वात्मनि विलापितः। सा तादृशः अपि प्रचण्ड अग्निः भगवत्यां प्रवीयते इति शक्तिस्तुतिमुखेन लोकोत्तरमहिमां स्तौति। त्वत्क्रमोपहत भानुमण्डलः तत्क्रमोपहत भानुमण्डलः क्रोधयेष लयवग्निरुत्थतः क्रोध एष लयवन्निरुद्धतः विश्वभक्षणरसा मरीचयो विश्वभक्षणरसा मरीचयो यस्य भीमविभवास्त्वया हताः। यस्य भीमविभवास्त्वया हृताः। त्वत्क्रमोपहत भानुमण्डलः येष क्रोधः लयवन्निरुद्धतः विश्वभक्षणरसा मरीचयः भीमविभवाः सर्वापि त्वया हृताः अर्थात् त्वया स्वस्मिन् प्रविलापिता। त्वत्क्रमेण त्वयि भानुमण्डलः 12 रश्म्यात्मकः भानुमण्डलः त्वयि प्रविलीयते। क्रोध एष लयवग्निरुत्थतः। क्रोधः तत्र किं वर्तते? श्रीमद्भागवतम् अधीयते, भागवतं भववीजी उपसंहृत रोषामर्षवेगः अस्ति। उपसंहृत रोषामर्षवेगः भगवान् अनन्तः पाताललोके आस्ते। तो क्रोधं संवरति। यावत् सृष्टेः प्रलयः न प्रसज्यते तावत् कालाग्निरुद्रः अतीव क्रोधं संहृत्य निवसति। क्रोध एष लयवह्निरुत्थतः। उत्थतवह्निः लयवह्निः प्रलय कालीना वह्निः महासंवर्तकाग्निः यथा पौराणिकेषु प्रसिद्धः सा क्रोध एव विश्वभक्षणरसा। यथा ये स्वादुव्यञ्जनादीनां केचन ये घस्मरा औदरिकाः भवन्ति, तेभ्यः पेटकं लट्टुकम् और किं किं भवति रसगोलकम् इत्यादीनां भक्षणे ते अदैव रसिकाः भवन्ति। एवं सम्पूर्णं विश्वजातं भक्षणे भगवती अतीव रसवती। तस्य भगवत्याः रस्यत्वं भवति। यस्य भीमविभवाः त्वया हृता। या मरीचयाः यासां भीमवैभवः त्वया पूर्वमेव हृताः अर्थात् त्वयि असति वह्नेः सूर्यस्य तापकत्वं, वह्नेः प्रकाशकत्वं, वह्नेर्दाहकत्वं और सूर्यस्य चन्द्रमसः द्युम्ना अर्थात् द्योतकत्वं तत्सर्वं पूर्वमेव त्वया अपह्रियते। पश्चादेतानपि आत्मसात् करोति। विश्वसंहार क्रीडाशीले तव क्रमेण पूर्वं पद्याभ्याम् उपहतं भानुमण्डलं यत्र यत्र उद्धतो भीषणो लयवह्निः प्रलयाग्निः। सूर्यमण्डले एकर्षि नाम अग्निर्भवति।
केषाञ्चित् मते सा एव एकर्षिरग्निः कालाग्निरुद्रः प्रलयाग्निः भीमो भयङ्करो विभुवो विशिष्टैश्वर्यं यासां ता विश्वभक्षणे रस आनन्दो यासां ता मरीचयः किरणाः भानुकरो मरीचि स्त्रीपुंसयुक्त्यमरः। तो भानुकरः रश्मयः मरीचयः किरणाः इति पर्यायत्वेन स्वीक्रियन्ते, किन्तु अत्र मरीचयः भवन्ति ये रश्म केवलं तत्र भानुः करः मरीचि तत्र भवन्ति जीवन्तः चैतन्याः, अत एव विमर्श रश्मिभूता भवन्ति मरीचयः और मरीचिभिः सम्भाषणम् अपि क्रियते। अव्यक्तलिङ्गिनं दृष्ट्वा सम्भाषन्ते मरीचयः। त्वया विमर्शकाल्या हता स्वात्मनि प्रविलापिता हता इति पाठेऽपि स एव अर्थः। विवेके पंचशतिक उक्त कालाग्निरुद्रकाल्या लक्षणम् उदाहरणीयम्। वरदा विश्वरूपा च कालाग्निरुद्रस्य ये कति कलाः सन्ति, 1 2 3 4 5 खट 7 8 9 10 कालाग्निरुद्रकाली च सा ज्ञेया अमरवन्दिता। अमरवन्दिताः कालाग्निरुद्रकाली काल्याः वरदा एका विश्वरूपा द्वितीया गुणातीता तृतीया परा चतुर्थी अघोषा पंचमी सस्वराः षष्ठी स्वस्थर रावाः सप्तमी कालाग्नि नवमी कालाग्निग्रसनोद्यता नवमी निरामया दशमी निराकारा एकादशा। तो 11 12 कलाः सन्ति। सा यद्वा 10 इव कला सा शाम्यति स्फुटं कालाग्निरुद्रकालीति सा ज्ञेया मरवन्दिता। अस्यैव क्रमस्तोत्रेऽपि सुस्पष्टम् अस्यैव अनुवादः क्रमस्तोत्रे वर्तते। मतान्तरे क्रमस्तोत्रस्य कर्ता पृथ्वीधराचार्याः सन्ति। शम्भुनाथः शम्भुनाथ अस्माभिः एवं स्तूयते श्रीशम्भुनाथ भवतो भुवनैकभर्तुः भाषा परा परमयी निगमान्तरस्थ। श्रीशम्भुनाथ परनामधेयः श्रीसिद्धनाथ परनामधेयः श्रीशम्भुनाथो भुवनैकनाथ तस्य प्रसादात् सुलभागमश्री पृथ्वीधरस्तोत्रमिदं चकार। पृथ्वीधराचार्येण अस्य श्लोकस्य अस्य कालाग्निरुद्र शम्भुनाथ इति नामधेयः सिद्धः अस्य कालक्रमस्तोत्रस्य कर्ता मन्यते। अस्माकं परम्परा कालक्रमाकान्तदिनेशचक्र कालक्रमाकान्तदिनेशचक्र क्रोडीकृतान्ताग्निकलापौग्रः क्रोडीकृतान्ताग्निकलापौग्राः कालाग्निरुद्रो लयमेति यस्याम् कालाग्निरुद्रोलयमेति यस्याम् प्राप्नोमि कालानलरुद्रकालीम्। तां नौमि कालान्नरुद्रकालीम्। अस्य पदसंगतिः एवं भवति। तां कालानलरुद्रकालीं नो कीदृशी कालानलरुद्रकालीं कालाग्निरुद्रो यस्यां लयम् इति। कालाग्निरुद्रः यस्मिन् प्रविलीयते। तो कीदृशः स कालाग्निरुद्रः क्रोडीकृतान्ताग्निकलाप उग्रः अन्तक कृतान्त अग्निकला उग्र कृतान्त अग्निकलापः येन क्रोडीकृतं स्वस्मिन् स्वाभ्यन्तरे निवेशितं न्यस्तम् और कालक्रमाक्रांत दिनेश चक्र कालक्रमेण यद्दिनेश चक्रः अर्थात सूर्यस्य द्वादश संख्यात्मक सूर्यचक्रं सूर्यस्य दिनेश चक्रं कालक्रमेण आक्रान्तः। कालक्रमेण तस्य सूर्यम् इदानीं सूर्यः कस्मिन् राश्यां वर्तते? मिथुने मिथुनार्कात् मिथुनार्क अग्रे किं भविष्यति? कर्कारकः कर्कारकः। तो मेष इत्यस्मात् कालकर्षिणी भगवती सूर्यं क्व स्थापितवती? वृखे वृकराश्यां। तदनन्तरं यदानीं संक्रान्तिकाले ततः आकृष्य पुनः मिथुने स्थापितवती। तो एवं अनादिकालात् सृष्टिकालम् आरभ्य यावत् प्रलयः तावत् भगवत्याः ये कालक्रमेण दिनेशचक्रः आक्रान्तः भवति तस्याः भीत्या दिनेशः द्वादशात्मा सन् राश्यान्तरं गच्छति।
क्रोडीकृतान्ताग्निकलाप कलाप उग्रं क्रोडीकृत्य तत्र सूर्यमण्डले एकर्षिः तत्र महासम्मर्दाग्निः इत्यादि रूपेण प्रलयाग्निः कालाग्निरुद्रः निवसति इति केचित्सु तन्त्रान्तरेषु एवं प्रसिद्धम्। क्रमस्तोत्र उदाहरणे चन्द्रिकोक्तलक्षणस्य साम्यं सुस्पष्टमेव। सूर्यं प्रमाणमित्याहुरिति वचनेन अग्नेरपि लयः प्रमाणांश अंशलय एव। ये अग्न्यादीनां अंशतः एव लयः भवति। अत्र सर्वत्रापि लये त्रिपुट्या लय एव। प्रतिप्रमाणप्रमेय इति त्रिपुट्याः एव लयः अत्र भवति। एतत्र परापरा अपरा कालसङ्कर्षिणी इति चतस्रः शक्तिः। ये त्रिशूलं भवति, देव्याः त्रिशूलं भवति। त्रिशूले अत्र भवति परा, अत्र भवति परापरा, अत्र भवति अपरा, और त्रिशूलस्य दण्डे भवति कालकर्षिणी। चतस्रः शक्तयः सृष्टिति संहारभेदेन गुणिता 12 संख्या भवन्ति। कथं भवति? सृष्टि संहारः कति जाता? 3। तदनन्तरं सृष्टि संहार 6। सृष्टि संहार सृष्टि संहार स्थिति संहारः कति जाता? तो 9। एवं सृष्टि संहार तुरीय अर्थात अनाख्य यद्वा भाषा, अनाख्या सृष्टि अनाख्य स्थिति अनाख्य संहार। तो एतेषां निदानं परा अपरा परापरा पराकालकर्षिणी इति स्थितिसंहारभेदेन गुणिता 12 संख्या भवति। ता एव 12 संख्याका सूर्यस्य रश्मयः भवन्ति। कालक्रमेण आक्रान्तदिनेश चक्रः। दण्डमुण्डक्रमभेदवर्णनप्रसङ्गेन अत्र स्वात्मरूप परतत्वस्य परिपूर्णावृत्तिः संहारे एव महार्थनाम्न्या अन्यत्र वर्णितम्। ये महार्थनाम्ना अस्य स्वात्मस्वरूप परतत्वस्य परिपूर्णां वृत्ति, ये महार्थ मंजरी इति नामधेये ग्रन्थे तत्र लिखितं न हि ध्यानं मुखमुद्रादिकल्पना विश्वाहंकृति पुष्पैः पूजनं मत। तत्र विश्वाहंकृति पुष्पैः पूर्णाहंतायाः स्वात्मस्वरूप परतत्वस्य परिपूर्णावृत्तिः एव वृत्तिः संहार भवति इति महार्थनाम्न्या। महार्थनाम इति महार्थमञ्जरी अपि भवति। महानय प्रकाशः अपि केषाञ्चित् महार्थ इति नाम्ना निर्दिश्यते। अथेदानीं भगवत्या मरीचयः कर्दरीभूताः क्रमेण मीयमाने माद्रीरूपां त्रिपुटीम् आत्मसात् कुर्वत्यः काल्याः शुश्रूषां कुर्वाणाः दृश्यन्त। मरीचि स्तुतिमिषेण मातरं स्तुनुवन् प्रभावमाहात्म्यं विनेयेषु दृढयति। ये सर्वापि मरीचयः रश्मयः भगवत्याः परिचारिका सदृश्याः भवन्ति। यदा काचित् राजमहिलादयः एकाकिन्यः न भ्रमन्ति, तासां सहैव तस्याः परिचारकाः परिकराः बहुविधाः बहुषु स्थिताः। यदा इदानीं नेतारः गच्छन्ति, नेतारः तेषां ये किं चमचा इति पदवाच्येभ्यः परिवृताः नेतारः भवन्ति। एवमेव भगवत्या मरीचयः अपि देव्याः शुश्रूषां कुर्वाणाः दृश्यन्ते। किं वर्तते? सदयोद्भूताभिर्गृणिमाद्याभिरविता निषेभ्ये नित्यीपम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य तृणयन सुवृद्धिं तृणयतः महासम्मर्दाग्निरविरचयति वीरायनविधिम्। अत्र भगवत्याः मरीचयाः कर्तृभूताः क्रमेण मात्रमेयात्मकं त्रिपुट्याम् आत्मसात् कुर्वत्यः भगवत्याः कला रश्मयः भगवत्याः शुश्रूषां कुर्वन् परिचारिकाः सन्। ग्राह्यमत्र पुरतो हरन्ति ते ग्राह्यमत्र पुरतो हरन्ति ते
यद पृथक ग्रहणमप्यसुं ततः यत् पृथक् ग्रहणमप्यसुं ततः ग्राहकांश्च वरदे मरीचयः ग्राहकाश्च वरदे मरीचय निरपितो जगद्विजृम्भणः कास्त्वदर्पितजगद्विजृम्भणा अस्य विचारः श्वः करिष्यामः। ॐ नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ॐ नमः शिवाय सततं पञ्चकृत्यविधायिने स्वात्मो परमार्धा गुरुभ्यो नमः। नारायण।